सूर्यकोटिसम समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वागर्ताविव सम्पृक्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। धन्यवादः। नमो नमः। सुप्रभातम्। नमो नमः। सामान्य तत्पुरुषस्य विषयं वयं किञ्चित् अधीतवन्तः गत कक्ष्यासु। इदानीम् एकवारं तस्य पुनरवलोकनं कृत्वा अग्रे सरेम। तत्र सामान्य तत्पुरुषे प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी इति प्रभेदाः सन्ति। तेषां विग्रहवाक्यं कथं भवति, समस्तपदं कथं भवति इति अधीतवन्तः। इदानीं समस्तपदं वक्तव्यं, तदनन्तरं समास नाम अपि वक्तव्यम्। प्रथमं दिलीप महोदय। आं महोदय। भगवद्गीता। क्षम्यतां, तत्र विग्रहं वक्तव्यम्। समस्तपदमस्ति एव तत्र भगवद्गीता इति। तस्य विग्रहं करणीयम्। न जानामि महोदय। अन्यः कोऽपि वक्तुम् इच्छति वा? माधुरी महोदये। आं वदामि। भगवतस्य गीता, भगवद्गीता षष्ठी तत्पुरुषम्। तत्र भगवता गीता इति वक्तव्यम्। भगवता कथिता, भगवता उपदिष्टा इति। अग्रे शंकरी महोदये। कूपं पतितः कूपपतितः द्वितीया तत्पुरुषः। अग्रे शारदा महोदये। शारदा महोदये। अहं वदामि वा? वदतु महोदय। वृकात् भीतिः, वृकभीतिः पंचमी तत्पुरुषः। सम्यक्। भाग्या महोदये। वेदे पंडितः वेदपंडितः। वेदपंडितः तत्र सप्तमी तत्पुरुषः। सुंदरेश महोदय। गवेहितं गवेहितं सप्तमी तत्पुरुष। एवं वा? हितशब्दः कुत्र आगच्छति? बलिहित सुखरक्षितैः कुत्र अस्ति? न स्मरन्ति। गवेहितं चतुर्थ अभ्यासः करणीयः। चतुर्थी।
तत्र गोहितम् इति गोहितम्। भवति। अग्रे शुभदा महोदये। आत्मनः संयमः आत्मसंयमः षष्ठी तत्पुरुषः। इदानीं समस्तपदं वक्तव्यम्। उषा पाटील। मम पुस्तकं मदर्थपुस्तकं तु नास्ति। मदीय पुस्तकम्। एवं वा? मत्पुस्तकं मत्पुस्तकं। मत्पुस्तकं षष्ठी तत्। धनश्री महोदये। भवता श्रुतं भवच्छ्रुतं भवच्छ्रुतं तत्र तृतीया। अग्रे का वदति? दिलीप महोदय भवानेव वदतु। सर्वेभ्यः इयं सर्वार्थम् इयम् इत्यस्ति किल? सर्वेभ्यः इयम् इत्युक्ते स्त्रीलिङ्गं। श्रीलिङ्गं। तदा सर्वार्था चतुर्थी तत्पुरुष। माधुरी महोदये। आम् अस्मभ्यां भीतः पंचमी तत्पुरुष अस्ति। पंचमी तत्पुरुष अस्ति। अस्मद्भीतः अस्मद्भीतः पंचमी तत्पुरुषः। भाग्य महोदये। त्वां श्रितः त्वां श्रुत वदामि वा? वदतु महोदय। युष्मच्छ्रितः। त्वच्छ्रितः। ओके। एकवचने अस्ति चेत् त्वत् भवति। ओके ओके ओके। अग्रे अग्रे शंकरी महोदय वदतु। युष्माभिः भुक्तं युष्मद्भुक्तं तृतीया तत्पुरुषः। अग्रे विग्रहम् उक्त्वा समासनाम वक्तव्यम्। का वदति? शारदा महोदय वदति वा? शारदा महोदय नास्ति वा? सुंदरेश महोदय। अर्धग्रामः अर्धग्रामः अर्धस्य ग्रामः अर्धग्रामः अर्धग्रामः हाफ अर्थः कः? अर्धग्रामः हाफ विलेज अर्धग्रामः। तदा विग्रहं कथं भवति? अर्धग्रामः हाफ विलेज
अर्धानां ग्रामः वर्धग्रामः अस्तु अग्रे उषा पाटिल महोदय अर्धं ग्रामस्य प्रथमा तत्पुरुषः प्रथमतत्पुरुषः अग्रे धनश्री महोदय भूतबलिः भूतेभ्यः भूताय बलिः तत्र भूताय भूतेभ्यः भूताय भूतेभ्यः किमपि चलति न तदेव भूतबलिः इति समस्तपदं भवति भूताय भूताभ्यां भूतेभ्यः सर्वम् अग्रे शरद जोशी महोदय नृत्य कुशलः नृत्ये कुशलः सप्तमी तत्पुरुष केलै अग्रे भाग्या महोदय लोकहितं लोकाय हितं लोकाय अथवा लोकेभ्यः लोकेभ्यः लोकाभ्यां लोकेभ्यः हितम् अग्रे दिलीप महोदय आं महोदय व्याघ्रभीतः व्याघ्रात् भीतः पंचमी तत्पुरुष सम्यक् व्याघ्रात् भीतः पंचमी तत्पुरुषः माधुरी महोदये वृक्षमूलं वृक्षस्य मूलं षष्ठी तत् अग्रे शुभदा महोदये नखभिन्नः नखैः भिन्नः तृतीया तत्पुरुष उषा पाटिल वनगतः वनं गतः द्वितीया तत्पुरुष द्वितीया तत्पुरुषः धनश्री महोदय विद्याविहीनः विद्यया विहीनः तृतीया तत्पुरुष सम्यक् अग्रे शरद महोदय शरद जोशी शरद जोशी महोदय भाग्या महोदय गृहरक्षणं गृहस्य रक्षणं षष्ठी तत्पुरुष दिलीप महोदय आं महोदय एकोना एकेन उना तृतीया तत्पुरुष अग्रे माधुरी महोदय आम् रणशूरः रणे शूरः सप्तमी तत्पुरुष अग्रे शंकरी महोदय मद्भक्तः मम भक्तः षष्ठी तत्पुरुषः सुंदरेश महोदय महोदय एका शंका अस्ति अस्मत् युष्मत् एकवारं पुनः वदतु पुनः वक्तव्यं वा सम्यक् क्लेशः जायते तत्र एवं वा अस्मत् मित्रं पंचमी तत्पुरुष अस्मत् अस्मत् अस्मन् मित्रं
तत्र आवयोः अस्माकम् इति वक्तव्यम्। अग्रे कः वदति? महोदय अत्र अस्मन्मित्रम् आ, अस्मत् मित्रं सन्धि एव अस्मत् मित्रम् इति तस्य सन्धि अस्मन्मित्रम् अग्रे अग्रे कः वदति? अस्मत् आं महोदय त्वं तद्भयम्। त्वद्भयं तुभ्यः त्वद्भयं युवयोः वयो मयूः त्वयोः भयं युष्मात् सुन्दरेश महोदय किञ्चित् अभ्यासः करणीयः। गृहकार्यं न करोति वा? किमर्थं? किञ्चित् व्यस्तः भवति। अरे सर्वे व्यस्ताः भवन्ति एव। कस्य एतादृश समयः भवति? You should manage your time. Correct. Otherwise you are wasting your time actually. I don't have any loss, but if you learn it would be nice. And I too can say, see, my student is doing well. किञ्चित् अभ्यासं करणीयम्। महोदय अत्र 14 उदाहरणे अस्मत् मित्रं यदि अस्ति तत्र षष्ठी तत्पुरुषः अस्मत् पुत्रम् इति अस्मत् पंचमी बहुवचनम् अस्ति न? अस्मात् is पंचमी. अस्मत् is प्रातिपदिकं, right? अस्मत् मित्रम् अस्मत् इति पंचमी बहुवचनम्। न अत्र समस्तपदं कथं भवति? तत्र प्रातिपदिकं स्वीकृत्य कुर्मः किल? वयोः अस्माकम् इति अस्ति। अस्तु एकवारं तत्र एतत् अस्मद्युष्मद् पश्यामः वा? अनन्तरं अस्मद्युष्मद् एकनिमिषं सौकर्यं एकनिमिषं गतकक्ष्यायामेव आसीत् किल? एकनिमिषं गतकक्षायां षष्ठी विभक्ति सप्तमी विभक्ति अभवत्। एवं वा? आम्। षष्ठी सप्तमी। अस्तु अत्र अस्ति मम समीपे तु तद् दृश्यते। एकवारं पश्यामः। अत्र पश्यन्तु अस्मद् युष्मद् शब्दयोः एकवचने त्वत् मत् इति आदेशः भवति। तव पुत्रः तत्र कथं भवति? त्वत्पुत्रः। युवयोः पुत्रः इत्यत्र युष्मत्पुत्रः। मम गृहं मद्गृहम्। अग्रे अस्माकं गृहं तदा अस्मद्गृहम्। तदनन्तरं त्वया कृतं त्वत्कृतं
युष्माभिः कृतम् युष्मद् कृतम् युष्मत् युष्मत् मह्यम् इदम् मदीयम् मदिदम् मदिद् तत्र मदर्थं भवति वा मदर्थम मदर् अस्मभ्यम् इदम् अस्मत् मयार्थम ममार्थम् अस्मदार्थम् अस्मद् अस्मदर्थम् अस्मदर्थम अवगतं वा क्लेशः अस्ति वा सम्यक् न जातं अधुनापि सरावः आवश्यकः तत्र पश्यन्तु तव पुत्रः त्वत्पुत्रः मम गृहं मद्गृहं तदनन्तरम् अस्माकम् इत्यत्र अस्मद् अस्मद् युवयोः युष्मत् अस्माकं षष्ठी युष्माभिः तत्र युवयोः इत्यत्र युष्मत् पुत्रः युष्माभिः युष्मत् कृतम् युष्मत् युष्मत् एव आगच्छति तृतीया तत्पुरुष अस्ति तत् युष्माभिः कृतं युष्मत् कृतं तदनन्तरं अग्रे अपि पश्यामः तव दासः त्वद्दासः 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 त्वत् दासः त्वद्दासः युष्माकम् अपेक्षा युष्माकम् इत्यस्ति चेत् बहुवचनं युष्मत् युष्मद् युष्मत् अपेक्षा युष्मद् दपूर्ण आवयोः मैत्री आवयोः किं कृतवन्तः पूर्वं अस्मत् अस्मत् मैत्री अथवा अस्मन् मैत्री तत्र सन्धिः भवति अनुनासिक संज्ञा मम निवासः मत् निवास तत्र मन्निवासः तत्र मम गृहम् इत्यत्र किं कृतवन्तः मद्गृहं मम निवासः अत्र किं कुर्मः मन्निवास न भवति अवगतं वा अस्माकं कर्तव्यम् अत्र अस्मत् कर्तव्यम् अग्रे मम दायित्वं मद्दायित्वं तत्र मम गृहं मद्गृहं मम दायित्वं मद्दायित्वम् अवगतं वा मम निवासः मन्निवासः अग्रे पश्यामः वा एकनिमिषम् इदानीं वयं एतत् भवत् किल
इत्यस्य अस्तु अद्य वयं एतस्य इदानीं गृहरक्षणम् एतद् अभवत् वा? अभवत्। अभवत् वा? एतत् सर्वम् अभवत् किल? त्वद्भयं त्वत् भयं मत् भक्तः मद्भक्तः मम भक्तः एवं युष्मद्हितं कः वदति? शरद जोशी महोदय वदतु। त्वत्युद्धितं युष्मद्धितम् इत्यस्ति किल? युष्मभ्यं हितम्। हितं हितं युष्मभ्यं धन्यवाद चतुर्थी हितम् इत्यस्ति किल? हितं हितः चतुर्थी तत्पुरुषः। तत्कृतं धनश्री महोदये। त्वया कृतं तेन कृतं। तेन अथवा तया तत्कृतम्। अग्रे उषा पाटिल महोदय। भवत् नाम हम्म पंचमी तत्पुरुष अवल्नाम नहीं भवतः भवतः नाम भवतः नाम भवन्नाम अवगतं वा? आमां षष्ठी तत् अग्रे अद्य कर्मधारय समासः इत्यस्मिन् विषये पठामः। तत्पुरुषसमासस्य प्रथमप्रभेदः आसीत् सामान्य तत्पुरुषः। तत्र 7 प्रभेदान् किञ्चित् पठितवन्तः। इदानीं तत्पुरुषसमासस्य द्वितीयप्रभेदः अस्ति कर्मधारय समासः। कर्मधारय समासः इत्युक्ते किम् इति कोऽपि वक्तुम् इच्छति वा? माधुरी महोदये वदति वा? आम् अत्र द्वयोः पदौ प्रथमा विभक्त्यान्तं भवति। एतयोः कारणयोः एतत् कारणमस्ति समानाधिकरण कर्मधारय। केवलं प्रथमा विभक्तौ भवति इति कारणतः तत्र कर्मधारयः समानाधिकरणः इति न वक्तुं शक्यते। विशेषणं समानविभक्त्यन्तम् तत्र सामान्याधिकरण्यं पूर्वपदेन उत्तरपदेन च एक एव पदार्थः उच्यते। इत्युक्ते एकस्य एव पदार्थस्य विषयः तत्र तस्य विषयः विषयं वदामः। इदानीं गृहं गतः अत्र कर्मधारय समासः अस्ति वा? नास्ति द्वितीय तत्पुरुषः किमर्थं नास्ति तत्र? गतः आगत श्रित आश्रित पतित उत्तरपद प्रधान अस्ति। तत्र तत्सर्वं सम्यक् एव, किन्तु तत्र पूर्वपदम् एकं गृहं गृह इति पदार्थं वदति, गतः इति अन्यपदार्थं वदति। कश्चन बालकः गतः, बालकः गृहं गतः इति। तदा तत्र
सामान्याधिकरणं नास्ति तत्र। एवमेव रामस्य भक्तः, तत्र रामभक्तः इति वदामः किल। रामभक्तः तत्र रामः एक पदार्थः, भक्तः अन्य पदार्थः। तदेव तत्र समानाधिकरणम् इति वक्तुं न शक्यते। किमर्थम् इत्युक्ते रामः एकः पदार्थः, भक्तः रामस्य भक्तः सः, अतः सः अन्यः एव पुरुषः। अत्र न एकः एव। विशेषण अत्र किम् इत्युक्ते उन्नतः वृक्षः, वृक्षस्य विषयमेव तत्र चर्चा भवति। अतः उन्नतः वृक्षः इत्यत्र वृक्षः इति एकः पदार्थः, तस्य औन्नत्यस्य विषये अन्य पदार्थः, तस्य समानाधिकरणे एव तस्य प्रयोगः। अत्र वृक्षः विशेष्यः, औन्नत्यं तस्य विशेषणम् इति वदामः। विशेषण विशेष्य भावः इति वदामः, समानाधिकरणः इति वदामः। अवगतं वा? अग्रे कर्मधारय समासे कति प्रभेदाः सन्ति? जानन्ति वा कोऽपि? षट् प्रभेदाः। षट् नास्ति, 9 प्रभेदाः। तत्र विशेषण पूर्वपद कर्मधारयः, तस्य एव अद्य वयं पठामः। तत्र विशेषण पदं पूर्वपदं भवति। उन्नतः वृक्षः इदानीं दृष्टवन्तः किल, तत्र विशेषणम् उन्नतः इत्यस्ति किल, तदेव। तदनन्तरं विशेषण उत्तरपद, तत्र किं भवति? विशेषणपदम् उत्तरपदे भवति। तदनन्तरं विशेषण उभयपद, उपमान पूर्वपद, उपमान उत्तरपद, अवधारणा पूर्वपद, संभावना पूर्वपद, मध्यमपद लोप, तदनन्तरं मयूरव्यंसकादि। अस्माकं कृते अधिकं नास्ति अत्र कोविदपुस्तके, अग्रे पश्यामः। इदानीं विशेषण पूर्वपद कर्मधारयः, तत्र किं भवति? विशेषणं विशेष्यं मिलित्वा कर्मधारय समासः भवति। इदानीं दृष्टवन्तः उन्नतः वृक्षः, तदनन्तरं नीलः मेघः, नीलमेघः, सुन्दरं गृहं, सुन्दरं गृहं, सुन्दरगृहं, भयङ्करं वनं, भयङ्करवनम्। एवमेव। अवगतं वा? वीराः योधाः, वीरयोधाः। अस्तु, इदानीम् अभ्यासं कुर्मः। जैनमुनिः श्वेताम्बरं धरति। भाग्या महोदय, श्वेताम्बरम् इत्यस्ति किल, तत्र श्वेतम् अम्बरम्। अम्बरम् इत्युक्ते किम्? वस्त्रं। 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 श्वेतं वस्त्रम् इत्यर्थः।
श्वेतम् अम्बरं धरति। जैनमुनिः श्वेतम् अम्बरं धरति। पूर्वपदं विशेषणं हा, उत्तरपदं विशेषणम्। अग्रे माधुरी महोदये। आम् अहम् अग्रिमसप्ताहे आगच्छामि। अग्रिमः सप्ताहः तस्मिन्। तस्मिन् सम्यक्। तत्र सप्ताहे इत्यस्ति किल, अतः पूर्वं वयं किं कुर्मः, प्रथमा विभक्त्याम् उक्त्वा तदनन्तरं यथा सन्दर्भोचितं तस्य उपयोगं कुर्मः। तस्मिन् अग्रिमः सप्ताहः तस्मिन्। अग्रे कः अस्ति अग्रे? दिलीप महोदय वदतु। आम् आकाशे नीलमेघाः दृश्यन्ते। नीलः मेघाः। नीलः नीलामेघाः। नीलाः। तत्र पश्यतु महोदय, अत्र बहुवचनम् अस्ति किल, मेघाः। तदा विशेषणमपि बहुवचने एव। नीलाः मेघाः। तथा। भगिनी एकं प्रश्नं। नीला च मेघा च नीलमेघाः। तस्य विषये अग्रे पश्यामः। इदानीम् एतदेव अभ्यासः। तदनन्तरं शारदा मनीषा महोदये वदतु। उन्नतः वृक्षः तेषु। उन्नताः वृक्षाः तेषु। अग्रे उन्नतः वृक्षः। अत्र वयं यदि उन्नतः वृक्षः इति वदामि चेत् तत्र तेषु इति बहुवचनम् अस्ति किल, अतः उन्नताः वृक्षाः इति प्रथमा विभक्ति। तत्र प्रथमा विभक्तिः स्वीकरणीया। न एकवचनं योग्यं वा बहुवचने एव वदतु। उन्नतवृक्षेषु। यदि उन्नतः वृक्षः इति वदामः चेत् तेषु इति सम्यक् न भवति किल। अतः उन्नताः वृक्षाः इति बहुवचने एव वक्तव्यम्। यदि उन्नतवृक्षे अस्ति चेत् उन्नतः वृक्षः इति वदनीयं वा? एवमेव। अवगतं वा? सम्यक् स्पष्टं। तत्र सन्दर्भानुसारं वक्तव्यम्। शङ्करी महोदये वदतु। शबर्या रामाय मधुरफलानि दत्तानि। मधुरानि फलानि मधुरफलानि। कर्मधारय समासः। मधुराणि फलानि। तत्र मधुराणि इति विशेषणं, फलानि इति विशेष्यम्। अग्रे शारदा महोदये वदति वा? शुभदा शरद महोदय वदतु। वयं शुद्धं जलं पिबामः। शुद्धं जलम्। शुद्धं जलम्। अग्रे शुभदा महोदये। अत्र एकविषयः, तत्र किम् इत्युक्ते कर्मधारये विग्रहवाक्यं कथं भवति इत्युक्ते इदानीं महोदयेन पृष्टं किल, च तस्य उपयोगं कर्तुं शक्यते वा इति। तत्र उन्नतवृक्षः इत्यस्ति किल, उन्नतः वृक्षः एवमपि वक्तुं शक्यते। यदि विस्तृततया वक्तुम् इच्छामः तदा उन्नतः च सः वृक्षः च एवं वक्तव्यम्।
तत्र किं भवति उन्नतः च वृक्षः च इत्येव वदामश्चेत् तदा कर्मधारयसमासः न भवति। किमर्थम् इत्युक्ते तत्र विषयद्वयं भवति। यदि तत्र कर्मधारयसमासस्य एव वयं प्रयोगं कुर्मः चेत् तदा एकस्य एव विषयः। इदानीं तत्र रामः च कृष्णः च इति वदामः चेत् द्वयमपि विभिन्न पदार्थौ किल। अत्र उन्नतः वृक्षः इत्यत्र एकमेव पदार्थः, तस्य विशेषणं वृक्षस्य विशेषणम् अस्ति उन्नतः इति। अतः तत्र उन्नतः च सः वृक्षः च अथवा उन्नतः च असौ वृक्षः च, उन्नतः च उन्नताः च ते वृक्षाः च एवं वक्तव्यम्। अवगतं वा? बहु सुलभं भवति। उन्नतः वृक्षः एवं वक्तव्यम्। असौ कदा आगच्छति? असौ कदापि, एषः सः कदापि असौ। तत्र कर्मधारये सामानाधिकरण्यं बोधयितुम् अस्य सर्वनाम प्रयोगः करणीयः। तदनन्तरं लिङ्गादयः, लिङ्गं वचनं तत्सर्वं विशेष्यम् आश्रित्य एव भवति। विशेष्यस्य कः किं लिङ्गं किं वचनं तद्दृष्ट्वा विशेषणस्यापि लिङ्गवचनादि विषयाः वदामः। अवगतं वा? अग्रे अग्रे शुभदा महोदय। नीलमेघः कुत्र? नीलाः तत् मेघाः च। नीलमेघः, नीलमेघः वदतु महोदय, भवान् एव वदतु। नीलमेघः, नीलः च स मेघः, नीलमेघः सः मेघः च, सः मेघः च। नीलः च सः मेघः च, अथवा नीलः मेघः, नीलः च असौ मेघः च। बहुवचनमस्ति चेत् नीलाः च ते नीलाः च ते मेघाः च। तत्र भवनम् इति नपुंसकलिङ्गमस्ति किल, अतः उन्नतानि च इमानि भवनानि च इति भवति। अवगतं वा? अग्रे शुभदा महोदये। कठिनं कार्यं कर्मधारे। कठिनं कार्यम् इति एकविधम्। अन्यविधेन वक्तव्यं चेत् कठिनः च तत् कार्यञ्च। कठिनं तत्र कार्यं कस्मिन् लिङ्गे अस्ति? नपुंसकलिङ्गं। तदा विशेषणं कस्मिन् लिङ्गे भवति? कठिनं च तत् कार्यं। तदेव, कठिनं कार्यं बहु सुलभं। तदनन्तरम् एवम् अपि वक्तुं शक्यते, कठिनं च इदम् अथवा तत् कार्यं च। इदं तत् किमपि योजयतु, चिन्ता नास्ति। अवगतं वा? उषा पाटिल महोदय। मानवः श्रेष्ठः च
श्रेष्ठः मानवः अथवा श्रेष्ठः च अयं मानवः च। तत्र श्रेष्ठः मानवः इति सुलभतया वक्तुं शक्यते। श्रेष्ठः च असौ मानवः च अथवा श्रेष्ठः च सः मानवः च श्रेष्ठः च अयं मानवः च एवं वक्तुं शक्यते। विविध प्रकाराः। अस्तु अग्रे धनश्री महोदये। आप्तमित्रम् आप्तं मित्रम् आप्तं च असौ मित्रं च। तत्र आप्तं मित्रम् इति वक्तुं शक्यते। तदा आप्तं च तत् मित्रं च। महोदय मित्रम् आप्तम् इव इति अपि शक्यते वा? अत्र नास्ति। भगिनी आप्तञ्च इदं मित्रं च भवति। आम् इदं मित्रं किन्तु सः मित्रम् इति वक्तुं न शक्यते। किमर्थम्? नपुंसकलिङ्गम् अस्ति मित्रं। मित्रं नपुंसकलिङ्गम् अस्ति, अतः सः इति वक्तुं न शक्यते। तत् इदम् एतत् सर्वम् एतत् मित्रम् एवं वक्तुं शक्यते। अग्रे शरद जोशी महोदय। प्रधानमंत्री प्रधानः च असौ मंत्री। तत्र प्रधानः मंत्री इति अथवा प्रधानश्च असौ मंत्री च अन्तिमचकारः अपि बहु मुख्यः। अग्रे प्रियपुत्राः भाग्या महोदय। प्रियपुत्राः प्रियाः पुत्राः प्रियाः च एताः पुत्राः च एते सॉरी प्रियाः च एते पुत्राः च ते पुत्राः च एते पुत्राः च एवं। मनीषा महोदये। स्वाद्वन्नं स्वादम् अन्नम्। तत्र स्वादु अन्नं स्वादु अन्नं स्वाद्वन्नं स्वादु च तत् अन्नं च। तत्र स्वादु अन्नं स्वादु च इदम् अन्नम् अथवा तत् अन्नं च एवं वक्तुं शक्यते। अग्रे कर्मधारय समासे स्त्रीलिंग विशेषणानां पुल्लिंगवत् रूपं सर्वत्र इति न, तत्र केचन प्रसंगेषु इति वक्तुं शक्यते। तत्रापि यू विल हैव एक्सेप्शन्स। अस्तु सामान्य नियमः किम् इति पश्यामः। तत्र उन्नता बालिका इत्यस्ति किल, तत्र उन्नत बालिका इति भवति। अग्रे दिलीप महोदय। चतुरा नारी चतुर नारी
चतुर नारी। कुशला कर्म करी, कुशल कर्म करी। माधुरी महोदये। सुंदरी शाटिका, हम्म, सुंदर शाटिका। हाँ। शारदा महोदये। नास्ति वा? शुभदा महोदये। बुद्धिमती छात्रा, बुद्धिमान नहीं, बुद्धिमती छात्रा, तत्र प्रातिपदिकं किम् अस्ति? बुद्धिमत् बुद्धिमत् छात्रा। बुद्धिमत् छात्रा। उषा पाटिल महोदय। युवती नायिका, युवती नायिका। तत्र पुंलिङ्गवत् तदा किं भवति? युवन नायिका, युवन नायिका, युवन नायिका, युवन नायिका। तत्र युव तस्य नकारस्य लोपः भवति। युवनायिका, युवनायिका। अग्रे शंकरी महोदये। दीर्घरज्जुः, दीर्घरज्जुः। दीर्घरज्जुः, दीर्घरज्जुः। अग्रे शरद जोशी महोदय। रक्तालेखनी, रक्तलेखनी। धनश्री महोदये। मृद्वी पांचालिका, मृद पांचालिका। तत्र मृदु पांचालिका। मृदु। अग्रे मृदु शब्दस्य मृद्वीति स्त्रीलिंगी रूपः अस्ति वा? आम्। अग्रे सुंदरेश महोदय वदति वा? तीक्ष्णमतिः, तीक्ष्णमतिः। तीक्ष्णमतिः। अग्रे अन्य कोऽपि न उक्तवन्तः चेत् कृपया वदन्तु। अहं वदामि वा? वदतु महोदय। तन्वीलता, तनुलता। तनुलता। तनुलता इत्युक्ते किम्? शरीरः लता एव। न तत्र स्लेंडर क्रीपर, स्लिम स्लिम क्रीपर, क्रीपर लता क्रीपर। अस्तु। शक्तिमती संघटना का वदति? अहं वदामि। वदतु। शक्तिमत् संघटना। शक्तिमत् संघटना। अग्रे महत् शब्दः अस्ति किल कर्मधारय समासे। महत् शब्दस्य आत्वं भवति इत्युक्ते तत्र महत् भारतं तदा महाभारत। महाभारतम्। अग्रे महत् काव्यं, महाकाव्यम। काव्यम। भाग्या महोदये। महान् कविः, महाकविः। महाकविः। महाजनाः।
दिलीप महोदय. महान्तः जनाः Hmm. महाजनाः. महाजनाः. अग्रे. महती देवी Hmm. महादेवी. महादेवी. महती सेवा हाँ. महासेवा. मनीषा महोदये. महासेना Hmm. महती सेना तत्र अन्य अन्य रूपः कथं भवति? यदि महती सेना. महती च सा हम्म. सेना च महती च सा सेना च. अग्रे माधुरी महोदये. महानगरम महत् नगरम महत् च तत् नगरम च. तत् नगरं च अथवा एतत् नगरं च एवमपि वक्तुं शक्यते. अग्रे शङ्करी महोदये. महत् च वीराः च. महावीराः महान्तः च वीराः च ते वीराः च. महान्तः वीराः इति सरलतया वक्तुं शक्यते अथवा महान्तः च ते वीराः च. एते वीराः च एवमपि वक्तुं शक्यते. मम समीपे कोऽपि वीरः नास्ति अतः अहं ते वीराः इति वक्तुम् इच्छामि. अस्तु अस्तु. अग्रे शुभदा महोदय वदति वा? महानद्यः महत्यः नद्यः महत्यः नद्यः अथवा महत्यः च ताः नद्यः च. अग्रे उषा पाटिल महोदय. उषा पाटिल महोदय नास्ति वा? धनश्री महोदय. महत्यः वाक्यानि. तत्र वाक्यानि नपुंसकलिङ्गे अस्ति किल? वाक्यं नपुंसकलिङ्गम्. महन्तं वाक्यानि. तत्र महत् शब्दस्य पुल्लिङ्गे कथं भवति? नपुंसकलिङ्गे कथं भवति? महन्ति वाक्यानि. तत्र महावीराः इत्यत्र वयं किं कृतवन्तः? महान्तः वीराः इति उक्तवन्तः. तत्र महान् महान्तौ महान्तः इति अस्ति. अत्र नपुंसकलिङ्गे कथं कुर्मः? महत् महती महन्ति वा? तदेव महती वाक्यानि. महती वाक्यानि. न तत्र महत् महती महन्ति महन्ति जगति जगन्ति जगतेव जगतेव जगत्. महती वाक्यानि. महन्ति वाक्यानि. अत्र महन्ति वाक्यानि अथवा महन्ति च तानि वाक्यानि च एतानि वाक्यानि च अपि वक्तुं शक्यते. अग्रे शरद जोशी महोदय. महाभाष्यम्. महाभाष्यम्. महन्तं भाष्यम्. भाष्यं भाष्यं भाष्यम्. महान् भाष्यम्. महत्
महत् महद्भाष्यं महद्भाष्यं महत् भाष्यम अथवा नपुंसकलिङ्गं महत् महत् च तत् महत् च तत् भाष्यं च। अस्तु वा? इदानीं तत्र अग्रे किं कुर्मः इत्युक्ते तत्र नीलोत्पलम् इत्यस्ति किल, तत्र कथं भवति? नीलः च तत् उत्पलं च। उत्पलं च नीलं च उत्पलं च तत् उत्पलं च। नीलं च तत् उत्पलं च। नीलोत्पलानि नीलानि उत्पलानि उत्पलानि नीलानि तानि उत्पलानि च। तदनन्तरं तत्र नीलमेघः अभवत्, तत्र गम्भीरनादः इत्यत्र गम्भीरः च सः नादः च। गम्भीरः च असौ नादः च तथापि वक्तुं शक्यते। सः वक्तुं शक्यते वा न? सः अपि वक्तुं शक्यते। अस्तु, अग्रे कृष्णसर्पः कृष्णः च असौ सर्पः च। कृष्णः च सः सर्पः च। महाराजः महान् च राजः महान् च महान् च असौ राजा च। राजा च। प्रियभार्या प्रिया च सा भार्या च। प्रिया च असौ भार्या च प्रिय भार्या। आधी देते, अजून पाणी गरम नाही झालं. तदनन्तरं रमणीयलता, तत्र रमणीया च सा लता च अन्तिमचकारः अपि आवश्यकः। महोदय, असौ इति शब्दः स्त्रीलिङ्गे योजितुं शक्यते वा? सेम् अस्ति। अदस्य रूपं प्रथमं हियर् देर् एवमेव। प्रथमाश्रयः, तत्र प्रथमः च आश्रयः च। प्रथमः च आश्रयः अथवा आश्रमः किमपि। उत्तमगुणाः, उत्तमः च असौ गुणः च। गुणाः इति बहुवचने अस्ति चेत् उत्तमाः च गुणाः च ते गुणाः च। अवगतं वा? अस्तु, इदानीम् अद्य एवमेव कृतं मया। आरोग्यमपि सम्यक् नासीत्, अतः किं कुर्मः इत्युक्ते अग्रिमसप्ताहे कक्ष्या न भविष्यति। मम तत्र मम गृहे किञ्चित् कार्यक्रमः अस्ति, अतः अग्रिमसप्ताहस्य कक्ष्या समये भवन्तः कोऽपि किञ्चित् अभ्यासं कारयितुम् इच्छन्ति वा
अथवा अहम् एकं प्रश्नपत्रिकां दास्यामि, अस्मिन् समये एव सर्वे तस्य उत्तराणि दत्वा अस्माकं गृहपाठं यत्र स्थापयन्ति तत्र एव स्थापितुम् इच्छन्ति वा? आम्, तत्रैव योग्यं। तदेव योग्यं। पत्रिका एव योग्यं। अभ्यासः भवति। प्रश्नपत्रिका प्रेषयतु, वयं सर्वे गृहपाठं कृत्वा चर्चां कुर्मः। मंगलवासरे प्रथमः सिलेबस् चर्चा किम् कुर्मः। अस्ति? अद्य पर्यन्तं यत् किमपि पठितं तत् सर्वम् आगच्छति। चलति। तत्र छन्दस् अपि पठितवन्तः, तदनन्तरं अलङ्कारः। एवं कुर्मः वा? उत्तमम्। अस्तु, इदानीं किं भवति, अस्मिन् सप्ताहे गृहकार्यं न भवति। परीक्षार्थं सम्यक् पठन्तु सर्वे। अग्रिम सप्ताहे एतस्मिन्नेव समये प्रश्नपत्रिका मेल् रूपेण आगच्छति। तत्र सर्वे सम्यक् उत्तर सुन्दरेश महोदय, भवान् किञ्चित् अभ्यासं सम्यक् अभ्यासं करोतु कृपया। अस्तु, इदानीं समापयामः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। अस्तु, राम राम महोदय। धन्यवादः।